आप्यायस्व समेतते विश्वतः सोमवृष्णीयं भवावाजस संगते श्रीनन्दीश्वराय नमः इति क्षीरेण स्नापयामि क्षीरस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि आपोहिष्ठामयो भोस्तानुवुर्जेत धातना महेरणाय चक्षुषे यो वश्यवतमो रसस्तस्य भजेते हनः उशतीरिव मातरः तस्मा अरङ्गमामभो यस्य क्षयाय जन्मधा आपोजनयथाचनः क्षीरस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि दधिक्रावण्णोकारिशं जिष्णोरस्वस्य वाजिनः सुरभिणो मुखाकरत्प्रणआयुगं शीतार्षत् श्रीनन्दीश्वराय नमः इति दधिस्नानं समर्पयामि दधिस्नानानन्तरं शुद्धोदकस्नानं आपोहिष्ठामयो भवस्तानुवुर्जेत धातना महेरणाय चक्षुषे यो वश्यवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मारङ्गमामवो यस्य क्षयाय जन्मधा भोजनयधाचनः दधिस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि ओम शुक्रमसि ज्योतिषि तेजोसि देवो वत्सवितोत्पन्नात् छिद्रेण पवित्रेण वसो सूर्यसरस्वती श्रीनन्दीश्वराय नमः इति आज्यं स्नपयामि आज्यस्नानान् शुद्धोदकस्नानं समर्पयामि आपोहिष्ठामयो भवस्तानुवुर्जेत धातना महेरणाय चक्षुषे यो वश्यवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मता आभोजनयथाचनः आज्यस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि ओं मधुवातारतायते मधुक्षरन्धसिन्धवः माध्वीर्नः सन्तोषतिः मधुनक्तमतोषसि मधुमत्पार्थिवकुमरजः मधुतौर्यस्य नः पिता मधुमानो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माद्दीर्घाभो भवन्तु नः श्री नन्दीश्वराय नमः इति मधुस्नानं समर्पयामि मधुस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि आपोहिष्ठामयो भवस्तानुवुर्जेत धातना महेरणाय चक्षुषे यो वश्यवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मथा आपोजनयथाचनः मधुस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि सर्करान् स्नपयामि स्वादुः पवस्य दिव्याय जन्मने स्वाधुरिन्द्राय सुहवीतु नाम्ने स्वाधुर्मित्राय वरुणाय वायवे बृहस्पतिये मधुमाम् अथाभ्य इति सर्करेण स्नपयामि सर्करस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि आपोहिष्ठामयो भवस्तानुवुर्जे धातना महेरणाय चक्षसे यो वश्यवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामभो यस्य क्षयाय जन्मधा भोजनीयधाजनः इति सर्करस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि या फलनीर्या फलापुष्पायाश्च पुष्पणी बृहस्पतिप्रसूतास्तानो मुञ्चति गोहसः इति फलोदकेन भावयामि स्नपयामि अतः शुद्धोदकस्नानं वामदेवाय नमः वामदेवाय नमः इति स्नपयामि शुद्धोदकस्नानम् आपोहिष्ठामयो भवस्तानुवुर्जेत धातना महेरणाय चक्षुषे यो वश्यवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मधा भोजनयथाचनः इति शुद्धोदकस्नानम् ओम नमस्ते रुद्रमन्यवतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः यात इषु शिवतमा शिवं बभूव ते धनुः शिवाशरव्याय तवतया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः या मिषुं गिरिशन्तहस्ते बिभर्षस्तवे शिवां गिरित्रतां कुरु माहि गुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिसाश्चावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुंसुमना असतो अध्यवोचदधिभक्ता प्रथमो दैव्यो भिषग् अहीगुश्च सर्वाञ्जम्भयः सर्वाश्च यातु धान्यः असौ यस्ताम्रो अर्णवत बभ्रुषु मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु स्थिताः सहससो वैशागुं हेड ईमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृसन्नदृसन्नहदार्यः उतैनं विश्वाभूतानि सदुष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्वनुस्मपयोरात्मयोर्जां याश्च ते हस्त इषवः पराता भगवो भव अवतत्य धनुस्तुगुं सहस्राक्षसतेषु ते निशीर्य शल्यानामुखा शिवो नः सुमना भव विज्यं धनुक्कपर्दिनो विसर्यो बाणभागुम् उत अनेसन्नस्येषव आभुरस्य निषङ्गितिः या ते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्वमयक्ष्मया परिभुजा नमः
नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विस्वतः अथो येषु तिस्तवारे अस्मिन् निदेहितम् ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमस्तोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च अनियते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः सेव्याय च सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नो यो अप्सुयवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै नमो अस्तु तमुष्टिः यस्विषुः सुधन्वायो विश्वस्य क्षेति बीजस्य यक्ष्वामहेशौ मनसाय रुद्रं नमो बिर्देवमसृन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेचयो यगुं शिवाविमर्शनः एते सहस्रमयितुं पासा संच मे मयश्च मे प्रियं च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रोणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संभिश्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मे ऋतं च मे मृतं च मे यक्ष्मीं च मे नामयश्च मे जीवानन्दिकेशाय नमः। ओं ब्रह्मरूपिणे नमः। ओं शिवध्यानपरायणे नमः। ओं तीक्ष्णशरुङ्गाय नमः। ओं वेदपादाय नमः। ओं विरूपाय नमः। ओं वृषभाय नमः। ओं तुङ्गशैलाय नमः। ओं देवदेवाय नमः। ओं शिवप्रियाय नमः। ओं विराजमानाय नमः। ओं विराजमानाय नमः। ओं नटनाय नमः। ओं अग्निरूपाय नमः। ओं धनप्रियाय नमः। ओं सितचामरधारिणे नमः। ओं वेदांगाय नमः। ओं कनकप्रियाय नमः। ओं कैलासवासिने नमः। ओं देवाय नमः। भवाय देवाय नमः। ओं सर्वाय देवाय नमः। ओं ईशानाय देवाय नमः। ओं पशुपतिये देवाय नमः। ओं रुद्राय देवाय नमः। ओं उग्राय देवाय नमः। ओं भीमाय देवाय नमः। ओं महते देवाय नमः। ओं भवस्य देवस्य पत्न्यै नमः। ओं सर्वस्य देवस्य पत्न्यै नमः। ईशानस्य देवस्य पत्न्यै नमः। ओं वसुपतिये देवस्य पत्न्यै नमः। रुद्रस्य देवस्य पत्न्यै नमः। उग्रस्य देवस्य पत्न्यै नमः। भीमस्य देवस्य पत्न्यै नमः। महतो देवस्य पत्न्यै नमः। श्री विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी सहित श्री नंदिकेश्वराय नमः। इति नानाविध प्रबलपत्र पुष्पाणि समर्पयामि। धूपम् ओं बलाय नमः। धूपमाग्रापयामि। ओं बलाय नमः। धूपमाघ्रापयामि। ओं बलप्रमथनाय नमः। साक्षात् दीपं दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। ओं नघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। श्री नंदिकेश्वराय नमः। विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवता सहित श्री नंदीश्वराय नमः। इति कर्पूरानंद नीराजनं दर्शयामि। आनंद नीराजनानंदं शुद्धाचमनीयं समर्पयामि। नमस्करोमि नमः पार्वतीपतये। हर हर महादेव हर शंभो शंकर। श्रीमद्रमारमण गोविंदो हरि। ओं राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् काम